श्रीचण्डी अष्टोत्तरशतनामावलिः प्रारम्भः ॐ महेश्वर्यै नमः ॐ महादेव्यै नमः ॐ जयन्त्यै नमः ॐ सर्वमङ्गलायै नमः ॐ लज्जायै नमः ॐ भगवत्यै नमः ॐ वन्द्यायै नमः ॐ भवान्यै नमः ॐ पापनाशिन्यै नमः ॐ चण्डिकायै नमः ॐ कालरात्र्यै नमः ॐ भद्रकाळ्यै नमः ॐ अपराजितायै नमः ॐ महाविद्यायै नमः ॐ महामेधायै नमः ॐ महामायायै नमः ॐ महाबलायै नमः ॐ कात्यायन्यै नमः ॐ जयायै नमः ॐ दुर्गायै नमः ॐ मन्दारवनवासिन्यै नमः ॐ आर्यायै नमः ॐ गिरिसुताय नमः ॐ नमः ॐ महिषासुरघातिन्यै नमः ॐ सिद्धियै नमः ॐ बुद्धिदायै नमः ॐ नित्यायै नमः ॐ वरदायै नमः ॐ वरवर्धिन्यै नमः ॐ अम्बिकायै नमः ॐ सुखदायै नमः ॐ सौम्यायै नमः ॐ जगन्मात्रे नमः ॐ शिवप्रियायै नमः ॐ भक्तसन्तापसंहर्यै नमः ॐ सर्वकामप्रपूरिण्यै नमः ॐ जगत्करियै नमः ॐ जगद्धात्र्यै नमः ॐ जगत्पालनतत्पराय नमः ॐ अव्यक्तायै नमः ॐ व्यक्तरूपायै नमः ॐ भीमायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ अपर्णायै नमः ॐ ललितायै नमः ॐ विद्यायै नमः ॐ पूर्णचन्द्रनिभाननायै नमः ॐ चामुण्डायै नमः ॐ चतुरायै नमः ॐ चन्द्रायै नमः ॐ गुणत्रयविभागिन्यै नमः ॐ हेरम्बजनन्यै नमः ॐ काळ्यै नमः ॐ त्रिगुणायै नमः ॐ यशोधरायै नमः ॐ उमायै नमः ॐ कलशहस्तायै नमः ॐ दैत्यदर्पनिघादिव्यै नमः ॐ कान्त्यै नमः ॐ क्षमायै नमः ॐ शान्त्यै नमः ॐ पुश्च्यै नमः ॐ तुश्चै नमः ॐ धृत्यै नमः ॐ नमः ॐ वरायुधदगायै नमः ॐ धीरायै नमः ॐ गौर्यै नमः ॐ शकम्भर्यै नमः ॐ शिवायै नमः ॐ अष्टसिद्धिप्रदायै नमः ॐ वामायै नमः ॐ शिवामाङ्गवासिन्यै नमः ॐ धर्मदायै नमः ॐ धनदायै नमः ॐ कामदायै नमः ॐ मोक्षदाय नमः ॐ अपराय नमः ॐ चित्स्वरूपायै नमः ॐ चिदानन्दायै नमः ॐ जयश्रियै नमः ॐ जयदायिन्यै नमः ॐ सर्वमङ्गलमाङ्गल्यायै नमः ॐ जगत्रयहितैशून्यै नमः ॐ शर्वाण्यै नमः ॐ पर्वात्यै नमः ॐ धन्यायै नमः ॐ स्कन्दमात्रे नमः ॐ अखिलेश्वर्यै नमः ॐ प्रपन्नार्तिहराय नमः ॐ देव्यै नमः ॐ सुभगायै नमः ॐ कामरूपिण्यै नमः ॐ निराकारायै नमः ॐ साकारायै नमः ॐ महाकाल्यै नमः ॐ सुरेश्वर्यै नमः ॐ शर्वायै नमः ॐ श्रद्धायै नमः ॐ ध्रुवायै नमः ॐ कृत्याय नमः ॐ मृढान्यै नमः ॐ भक्तवत्सलायै नमः ॐ सर्वशक्तिसमायुकाय नमः ॐ शरण्यायै नमः ॐ सत्यकामदायै नमः इति श्रीचण्डी अष्टोत्तरशतनामावलिः सम्पूर्णम्